देवताभ्यो नमः शुद्धोत्कृष्णां समर्पयामि गन्धां दारयामि गन्धश्वोवरे अलङ्करणार्थे अक्षतां समर्पयामि सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते कुङ्कुमतोनं समर्पयामि ततः पुष्पै पूजयामि ॐ शिवाय नमः महेश्वराय नमः शम्भवे नमः पिनाकिनी नमः शशेखराय नमः कपटञ्जने नमः विरूपाक्षाय नमः नीललोहिताय नमः खड्वाङ्गिने नमः सितविष्टाय नमः अंबिकानाथाय नमः श्रीकण्ठाय नमः वर्तवत्सलाय नमः भवाय नमः सर्वाय नमः त्रिलोकेशाय नमः देवता प्रीत्यर्थं यात्पदनेत्या भद्रं पश्येमाक्षविद्यजत्राः स्त्रीरङ्गैः सुष्ठुभागं सस्तनोभिः स्वस्ति न इन्द्रो वृत्रस्यवाः स्वस्ति न पूषा विश्ववेदाः आवयो कलिशोः लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणी हिरण्यगर्भाभ्यां नमः शशिपुरन्दराभ्यां नमः अरुन्धती वसिष्ठाभ्यां नमः सीतारामाभ्यां नमः ग्रहदेवताभ्यो नमः ग्रामादिदेवताभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः मातृभ्यो नमः पितृभ्यो नमः आचार्येभ्यो सर्वेभ्यो ब्राह्मणेभ्यो नमः दिव्यधूपमात्रापयामि साक्षात् दीपं दर्शयामि धूपदीपानन्तराचमन्यान्तं परिमलपुष्पान् समर्पयामि अघोरेभ्यो सघोरेभ्यो घोरघोरत्रेभ्यः महादेवाय धीमहि